ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम न तमं हो न दुरितं देवा आसो अष्टमर्त्यं सजोषसो यमर्यमा मित्रो नयन्ति वरुणो अतिद्विषाः तद्धि वयं वृणीमहे वरुणमित्रार्यमन्न येनानिरंहसो यूयं पाथनेथा च मर्त्यमतिद्विषाः ते नूनन्नो यमूतये वरुणो मित्रो अर्यमा न यष्ठा उनो नेषणिपर्शिष्ठा उनः पर्षण्यतिद्विषाः यूयं विश्वं परिपाथ वरुणो मित्रो अर्यमा युष्माकं शर्मणि प्रिये स्याम सुप्रणीतयोतिद्विषाः आदित्यासो अतिसृधो वरुणो मित्रो अर्यमा उग्रं मरुद्भिः रुद्रं हुवेमेन्द्रमग्निं स्वस्तयेतिद्विषाः नेता आर ओषुणस्तिरो वरुणो मित्रो अर्यमा अतिविश्वा आनिदुरिता राजा आनश्चर्षणीनामतिद्विषाः शुनमस्मभ्यमूतये वरुणो मित्रो अर्यमा शर्म यच्छन्तु सप्रथ आदित्यासो यदीमहे अतिद्विषाः यथा आहत्यद्वसवो गौर्यं चित्पदिशिताममुञ्चता यजत्राः एवोश्वा अस्मन्मुञ्चताव्यं हः प्रता आर्यग्ने प्रतरन्न आयोः। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।